उत्प्रयोगारम्भः सोमसौम्यानुग्रहानुकूलैः सुमुहूर्ते कृतनित्यकृत्यः कृतमङ्गलस्नानः यजमानः मङ्गलमये शुचिस्थले प्रागग्रे बोधगग्रे कुशकम्बलाद्युतमासने प्राङ्मुखोपविश्य स्वदक्षिणतः धर्मपत्नीं चोपवेश्य हस्तौ प्रक्षाल्य बद्धाञ्जलिः गुरुगणपत्यादीन् नमस्कुर्यात्। श्रीगणेशाय नमः। ॐ श्रीसरस्वत्यै नमः। ॐ श्रीवेदपुरुषाय नमः। ॐ गणनाथ सरस्वती रविशुक्रबृहस्पतीन् पञ्चैतान् संस्मरन् नित्यं वेदवाणीं प्रवर्तयेत्। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षो मङ्गलायतनो हरिः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। ततो रक्षादीपं प्रज्वालयेत्। ॐ अग्निर्ज्योतिर्ज्योतिरग्निः सुवाहा सूर्यो ज्योतिर्ज्योतिः सूर्यः सुवाहा अग्निर्वर्चो ज्योतिर्वर्चः स्वाहा सूर्यो वर्चो ज्योतिर्वर्चः स्वाहा ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा। दीपाधिष्ठात्रिदेवतायै नमः। सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि। पवित्रमारणं श्रव्यमाणौ कुशत्रयं दक्षिणहस्ते कुशद्वयं पवित्रं धारयेत्। कुशपवित्राभावे हेम पवित्रं धार्यम्। पवित्रे स्थैति मन्त्रस्य परमेष्ठी प्रजापतिर्ऋषिः आपो देवता अनुष्टुप् छन्दः पवित्रे धारणे विनियोगः। ॐ पवित्रे स्थो वैष्णव्यौ सवितुर्वाः पुरासव उत्पूनां यच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्यार्थे पवित्रापाते पवित्रापूतस्य जतकामः पुने तच्छकेयम् इति मन्त्रेण कुशादि निर्मित पवित्रधारणं पवित्रीकरणम्। ॐ पुनन्तु मा देवजनाः पुनन्तु मनसा धियः पुनन्तु विश्वाभूतानि जातवेदः पुनीहि मा। ॐ अपवित्र पवित्रो वा यस्य देवर्षिः अनुष्टुप् छन्दः विष्णुर्देवता बाह्याभ्यन्तरपवित्रीकरणे विनियोगः। ॐ अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरः शुचिः। ॐ पुण्डरीकाक्षः पुनातु पुण्डरीकाक्षः पुनातु पुण्डरीकाक्षः पुनातु। आसनशोधनम्। ॐ पृथ्वीति मन्त्रस्य मेरुपृष्ठऋषिः सुतलं छन्दः कूर्मो देवता आसनशोधने विनियोगः। ॐ पृथ्वीद्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारयमान् देवी पवित्रं कुरु चासनम्। इत्यासनोपरि जलं प्रक्षिप्य ॐ भूम्यै नमः आधारशक्तये नमः कमलासनायै नमः। सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि। शिखाबन्धनम्। ॐ
ॐ मानस्तोक इति मन्त्रस्य कुत्स ऋषिः जगति छन्दः एको रुद्रो देवता शिखाबन्धने विनियोगः। ॐ मानस्तोके तनये मान आयुखिमानो गोखुमानो अश्वे कुरीरिखः मानो वीरान् रुद्रभामिनो वधीरेह विखमन्तः सदमित्वा हवामहे आचम्य प्राणानायम्य। ॐ केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः इति त्रिराचम्य गोविन्दाय नमः हस्त्यनेन हस्तौ प्रक्षाल्य। ॐ ऋग्वेदाय नमः ॐ यजुर्वेदाय नमः ॐ सामवेदाय नमः हस्तौ प्रक्षाल्य अथर्ववेदाय नमः। ततः प्राणायामत्रयं कुर्यात्। ओंकारस्य ब्रह्मर्षिः दैवी गायत्री छन्दः परमात्मा देवता सप्तव्याहृतीनां प्रजापतिर्षिः गायत्र्युष्णिगणष्टुभयति पङ्क्तित्रिष्टुब्जगत्यश्छन्दांस्यग्नि वायु सूर्य बृहस्पति वरुणेन्द्र विश्वे देवा देवताः तत्सवितुरिति विश्वामित्र ऋषिर्गायत्री छन्दः सविता देवता आनपो ज्योतिरिति शिरसः प्रजापतिर्षिर्यजुश्छन्दो ब्रह्माग्निवायु सूर्यो देवताः अनादिष्टप्रायश्चित्ते प्राणायामे विनियोगः। ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम्। ॐ आपो ज्योतिरसोमृतं ब्रह्मभूर्भुवस्वरो। एवं पूरकः कुम्भकः रेचकः क्रमेण त्रिवारं पठेत्। यजमानललाटे स्वस्तितिलकं कुर्यात्। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। स्वस्ति स्तूया विनाशाख्या पुण्यकल्याणवृद्धिदा विनायकप्रिया नित्यं वरदास्तु सदा तव। ॐ श्रीश्च ते लक्ष्मीश्च पत्न्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इषणन्निखाणामुम्म इखाण सर्वलोकम् इखाण। यजमानस्य उत्तरीयेण सह पत्न्या अञ्चलग्रन्थिबन्धनम्। ॐ तं पत्नीभिरनुगच्छेम देवाः पुत्रैर्भ्रातृभिरुतवा हिरण्यैः नाकं कृपणानाः सुकृतस्य लोके तृतीये पृष्ठे अधिरोचने दिवाः। ॐ स्वस्ति वाचनम्। हस्तेषु अक्षतपुष्पाणि गृहीत्वा आनो भद्रादीन् मङ्गलमन्त्रान् पठेयुः। हरिः ॐ मा आनो भद्राः करतवो जन्तु विश्वातो दग्धासो अपरीतास उद्भिदाः देवानो जथा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रासु मतिरेर्जूयतां देवानागुरातिरभिनो निवर्तताम् देवानागुंसख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वयानि विदाहुमहे वयं भगमित्रमदितिं दक्षं श्रीधम्म अर्जमणं वरुणगुं सोममश्विना सरस्वती नः सुभगामयस्करत तन्नो वातो मयो भुक्वातु भेखजन् तन्माता पृथिवी तत्पिता द्यौः
तद्ग्रावाणः सोमसुतो मयो भुवस्तादश्विना श्रेणुतन्धिष्ण्याजुवम् तमीशानं जगतस्तस्थुखस्पतिं धियं जिन्वमवसे भूमहे वयम् भूखानो यथा वेदसामसद्वृधे रक्षिता वायुरादब्धाः स्वस्ताये स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु रेखादशवा मारुताः वृष्णिमातराः शुभञ्जावानो विदधे कुजगमयाः अग्निजिह्वा मनवः सूराचक्षसो विश्वेनो देवा अवसागमन्निः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिर्व्यसेमहि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवा जतरानश्चकरा जरसन्तनूनाम् पुत्रासो जतरापितरो भवन्ति मानो मध्यारीरिखदायुर्गन्तोः अदितिर्द्यौरादितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् विश्वानि देव सवितर्दुरितानि परासुव ग्रन्थन्न आसुव द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः ॐ स्वस्ति श्रीमन्महागणाधिपतये नमः ॐ लक्ष्मीनारायणाभ्यां नमः ॐ उमामहेश्वराभ्यां नमः ॐ वाणी हिरण्यगर्भाभ्यां नमः ॐ शचीपुरन्दराभ्यां नमः ॐ मातापितृचरणकमलेभ्यो नमः ॐ इष्टदेवताभ्यो नमः ॐ कुलदेवताभ्यो नमः ॐ ग्रामदेवताभ्यो नमः ॐ स्थानदेवताभ्यो नमः ॐ वास्तुदेवताभ्यो नमः ॐ श्रीभ्यो देवेभ्यो नमः ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः निर्विघ्नमस्तु सिद्धिबुद्धिसहिताय स्वस्ति श्रीमन्महागणाधिपतये नमः ॐ सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् येषां हृदि स्थो भगवान् मङ्गलायतनो हरिः तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव
विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् स्मृते सकलकल्याणो भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिम् सर्वेष्वारम्भकार्येषु त्रयस्त्रिभुवनेश्वराः देवादिशन्तु नः सिद्धिं ब्रह्मेशान जनार्दनाः विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरान् सरस्वतीं प्रणौम्यादौ सर्वकार्यार्थसिद्धये विश्वेशं माधवं गुण्डिं दण्डपाणिं च भैरवम् वन्दे काशीं गुहां गंगां भवानीं मणिकर्णिकाम् वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा गङ्गासरोवरः श्रेष्ठः मङ्गलाख्यः सदाशिवः सत्यानुमतायैव सिन्धुना सम्परिवृतः मरीचिदेशे सुभगां समृद्धिं चैव शाश्वतीं प्रददातु सदा शाम्बः शिवः शशिनिभः प्रभुः।